श्री गुरुभ्यो नमः। इदानीं तत्र परिभाषा शब्देन निषेधशास्त्राणामपि ग्रहणम् इति तद्विषये पाठितम्। चतुर्थ अधिवेशनस्य एव अनुवृत्तिः विद्यते। संज्ञाशास्त्रस्य तु कार्यकालपक्षे न पृथग् वाक्यार्थबोधः किन्तु प्रदेशवाक्यार्थेन सह एव। इदानीं यथोद्देशं संज्ञा परिभाषम् इति परिभाषा, तत्र परिभाषासूत्रविषये यथोद्देशपक्षः कथम् अस्ति अथवा यथोद्देशपक्षे संज्ञासूत्रस्य स्थितिः कथम् अस्ति इति अस्माभिः पूर्वमेव दृष्टम्। इत्युक्ते यथोद्देशपक्षे एव संज्ञासूत्राणां पठनम् अन्यथा विद्यते, तस्मिन्नेव यथोद्देशपक्षे परिभाषासूत्राणां पठनं तावत् अन्यथा विद्यते इति तत् एतावत्पर्यन्तं पाठितम्। कार्यकालपक्षे परिभाषासूत्राणि कथं सन्ति इति तदपि प्रसङ्गात् पाठितं, विचारितं। कथं कार्यकालपक्षे परिभाषासूत्राणि तावत् स्वस्य उपदेशदेशं त्यक्त्वा तत्र विधिसूत्रस्य सन्निधिं प्रति एते गच्छेयुः इति तद् प्रसङ्गादुक्तं। परन्तु अत्र यतो कार्यकालपक्षे संज्ञासूत्राणां विषये संज्ञासूत्राणाम् अर्थः तावत् कुत्र बुध्यते इत्युक्ते विधिसूत्राणां सन्निधौ एव बुध्यते। संज्ञाशास्त्रस्य कार्यकालपक्षे तु संज्ञाशास्त्रस्य यथोद्देशपक्षे पृथक् वाक्यार्थबोधः जातः। तस्यैव संज्ञाशास्त्रस्य संज्ञासूत्रस्य कार्यकालपक्षे पृथक् न वाक्यार्थबोधः अपि तु विधिसूत्रस्य सन्निधौ विधिसूत्रेण एकवाक्यतया एव विधिवाक्यार्थेन साकं विधिवाक्येन साकमेव बोधः भवति। कथम् इत्युक्ते इदानीं पश्यन्तु, अदेङ्गुणः इति सूत्रं विद्यते। कार्यकालपक्षे अदेङ्गुणः इति सूत्रस्य पृथक् वाक्यार्थबोधः न, परन्तु कथं भवति, इदम् अदेङ्गुणः इति सूत्रम् आद्गुणः इति सूत्रेण साकम् एकवाक्यताम् आपद्यते। तत्र एकवाक्यता कथम्, आद्गुणः इत्यत्र गुणः इति एकं पदं विद्यते। तत्र गुणः नाम कः इति प्रश्ने अदेङ्गुणः इति एतत् सूत्रस्य तत्र तस्मिन् पदेन साकम् अन्वयः। तर्हि कथं भवति, अवर्णात् अचिपरे पूर्वपरयोः स्थाने अदेङ्रूपः गुणः एकादेशः। एवञ्च गुणः एकादेशः इत्युक्ते को नाम गुणः इति प्रश्नः भवेत्। अतः अदेङ्गुणः इत्यस्य आद्गुणः इत्यत्र विद्यमान गुणपदेन साकम् अस्य वाक्यस्य एकवाक्यता। एवञ्च अवर्णात् अचिपरे पूर्वपरयोः स्थाने अकार एकार ओकार रूपः गुणः भवति इत्येवं रीत्या अर्थः। संज्ञाशास्त्रस्य तु कार्यकालपक्षे न पृथक् वाक्यार्थबोधः किन्तु प्रदेशवाक्यार्थेन सह। तत्र प्रदेशवाक्यं नाम विधिवाक्यं, तेन विधिवाक्यस्य यः अर्थः तेन सह एव अस्य संज्ञाशास्त्रस्य बोधः भवति इति एवम् उक्तम्। एतेन किं फलं भवति, केवलं पठनार्थमेव वा? केचन छात्राः तावत् यथोद्देश पक्षानुसारिणः सन्ति, केचन छात्राः कार्यकालपक्षान्। किं छात्रान् अधिकृत्य एव एवं भेदः व्याकरणशास्त्रे अङ्गीक्रियते वा इत्युक्ते न, तस्य किञ्चित् फलं विद्यते। किं फलम् इत्युक्ते, अत एव अणोप्रगृह्यस्यानुनासिकः इत्येतदेकवाक्यतापन्नम् अदसो मात् इत्येतत् प्रति मुत्वादि असिद्धं न मुत्वादि असिद्धम् असिद्धत्वस्य कार्यार्थतया कार्यज्ञानोत्तरमेव तत्प्रवृत्तिः किञ्चित् वक्तव्यम्। इदानीम् अमू इति एकं रूपं विद्यते, तत् एकम् उदाहृत्य अहं वदामि।
रामकृष्णौ अमू आसाते इति विद्यते। तत्र अदस् इति प्रातिपदिकम्, अदस् इति प्रातिपदिकात् औ इति विभक्ति प्रत्ययः अदस् औ इति भवति। तत्र सकारस्य त्यदादीनाम् अह इत्यनेन सकारस्य अकारः भवति, एवञ्च अदस् सकारस्य स्थाने अकारः अद अ औ इति भवति। अतो गुणे इति सूत्रेण पररूपे कृते अद इत्यत्र दकारोत्तर अकारस्य परत्र विद्यमानस्य अकारस्य च स्थाने पररूपः अकारः एकः आदेशः, तेन अद औ इति भवति। इतः परं तावत् अद औ इत्यनयोः सन्धौ अदौ इति रूपं भवति। इदानीम् अदौ इति जातम्। अस्मिन् सन्दर्भे अदसोसेर्दादुदोमः इति एकं सूत्रम्। अदसः असेः धातु उः दहामः। एतच्च सूत्रं कुत्र विद्यते इत्युक्ते अष्टमाध्यायस्य द्वितीयपादस्य अशीतितमं सूत्रं विद्यते। इत्युक्ते एतत् परशास्त्रं विद्यते। एवं चिन्तयन्तु, किं सूत्रम्? अदसोसेर्दादुदोमः। इदानीं कथम् अस्ति? अदौ इति अस्ति, तस्मिन् किञ्चित् कार्यं कर्तव्यं। किं कार्यम्? अस्माकं कीदृशं रूपम् इष्टम् इत्युक्ते अमू इति रूपम् इष्टम्। अमू इति रूपसिद्धये अदौ इति लक्ष्ये अदसोसेर्दादुदोमः इति सूत्रस्य सञ्चारः कर्तव्यः। अदसोसेर्दादुदोमः इति सूत्रं कुत्र विद्यते? अष्टमाध्यायस्य द्वितीयपादे अस्ति। एवञ्च परशास्त्रीयं विद्यते। परशास्त्रेण अदसोसेर्दादुदोमः इत्यनेन अदौ इत्यत्र अस्माभिः कार्यं क्रियते। किं कार्यं? तत् सूत्रं पश्यतु। अदसः असेः धातु उः दहामः। अदसः, अदसः इत्युक्ते अदस् इति शब्दस्य असेः इति विद्यते, तत् त्यजामि। अदः अदसः इत्यत्र अदसः इति शब्दसम्बन्धीयः दकारः विद्यते, तस्मात् धातु उः, तस्मात् परत्र यः विद्यते तस्य स्थाने उ इति आदेशः भवति। अदौ अदौ इति विद्यते, अदस् शब्दः अयं। तत्र दकारात् परत्र कः विद्यते? औ इति विद्यते। औकारस्य स्थाने उकारः आदेशः भवति। उकारः विधीयते, विधेयः विद्यते। विधेयः, विधीयमानः, प्रतीयमानः, भाव्यमानः इति एतेषां सर्वेषाम् अर्थः समानः। भाव्यमानोऽपि उकारः सवर्णान् गृह्णाति इति एका परिभाषा। एवञ्च यद्यपि सूत्रे धातु उः इति ह्रस्व उकारः निर्दिष्टः, तथापि ह्रस्व उकारेण अष्टादशानामपि उकाराणां ग्रहणं कर्तव्यम्। एवञ्च दकारात् परत्र विद्यमानस्य स्थाने अष्टादश उकाराः विधीयन्ते इति सूत्रस्य अर्थः। अष्टादश उकाराणां मध्ये दीर्घ उकारः एव अत्र प्रवर्तते। किं कारणं? लक्ष्ये अदौ इत्यत्र दकारात् परत्र औकारः दीर्घः, दीर्घस्य स्थाने दीर्घः एव आदेशः उचितः इति कारणात् औ इत्यस्य स्थाने ऊकारः भवति। एवञ्च अदौ इति एतत् अदू इति भवति। इदं प्रथमं सूत्रं कथं विद्यते? अदसः असेः दात् उः इति विद्यते। द्वितीयः अंशः विद्यते दः मः इति। दः इत्यस्य दकारस्य स्थाने इत्यर्थः, मः इत्युक्ते मकारः। एवञ्च दकारस्य स्थाने मकारः इत्यर्थात् अदौ इत्यत्र दकारस्य स्थाने मकारः आदेशः भवति। तेन किं भवति? अमू इति रूपं सिद्ध्यति। इदानीम् अस्माकम् अमू इति रूपम् इष्टं, तदर्थम् अदसोसेर्दादुदोमः इति परशास्त्रं, परशास्त्रेण किञ्चित् कार्यम् अस्माभिः अत्र कृतं। कार्ये कृते अमू इति इष्टं रूपं सिद्धम्। एतावत्पर्यन्तं समाप्तं। परन्तु अन्यत् पश्यन्तु, अमू इत्यत्र ऊकारः विद्यते किल, तस्य प्रगृह्यम् इति एका संज्ञा अस्माकं व्याकरणशास्त्रे आवश्यकी विद्यते। कुत्र? किमर्थम् इत्युक्ते अमू आसाते इति एकः प्रयोगः। अमू इत्यत्र ऊकारः, आसाते इत्यत्र आकारः। तर्हि इको यणचि इति सूत्रेण ऊकारस्य स्थाने कदाचित् वकारः स्यात्। अमू इत्यत्र ऊकारस्य स्थाने कदाचित् इको यणचि सूत्रेण वकारः स्यात्। अस्माकं तावत् तत्र वकारः न इष्टः। कीदृशं रूपम् इष्टम् इत्युक्ते अमू आसाते इति तथा एव रूपं, तत्र सन्धिकार्यं विना
यथा प्रकृत्या यथा विद्यते तथा एव स्यात् अस्य प्रकृतिभावः इति नाम प्रकृत्या भवनं प्रकृतिभावः तर्हि प्रकृतिभावार्थं किं सूत्रम् इत्युक्ते प्लुतप्रगृह्याः अचिनित्यं यदा परत्र तावत् अच् वर्णाः सन्ति पूर्वत्र यदि प्लुतः भवेत् अथवा प्रगृह्य संज्ञकः कश्चन भवेत् प्रगृह्यः प्रगृह्यं प्लुतः इति उभयोः प्रकृतिभावः एव भवति सन्धिः न भवति प्लुतप्रगृह्याः अचिनित्यम् इति सूत्रेण अमू इत्यत्र ऊकारस्य ऊकारः प्लुतः वा न तस्य प्रगृह्यमिति संज्ञा अस्ति वा आम् तदर्थमेव एकं सूत्रम् आरभते पाणिनिः अदसोमात् इति सूत्रम् ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् सूत्रस्य कः अर्थः अदस्य शब्दः विद्यते अदस्य शब्दस्य सम्बन्धी अदस्य शब्दे सम्बद्धः यः मकारः विद्यते तस्मात् मकारात् परत्र ईदूदे द्विवचनमिति सूत्रात् ईत् ऊति इति अनुवर्तते तस्मात् मकारात् परत्र ईकारः अथवा दीर्घः ऊकारः यदि स्यात् तर्हि तयोः का संज्ञा प्रगृह्यमिति संज्ञा तर्हि अमू इत्यत्र अमू इति अदस्य शब्दः तस्य शब्दस्य अवयवी अस्ति मकारः अमू मकारात् परत्र ऊकारः विद्यते एवञ्च ऊकारस्य अनेन सूत्रेण प्रगृह्यमिति संज्ञा भवति एवञ्च अमू इत्यत्र ऊकारः प्रगृह्य संज्ञकः आसाते इत्यत्र अच् विद्यते तेन किं भवति प्लुतप्रगृह्याः अचिनित्यम् इत्यनेन प्रकृतिभावः भवति इष्टं सिद्ध्यति सर्वं साधु विद्यते परन्तु संशयः कः संशयः पश्यन्तु अमू इति रूपं विद्यते किल एतच्च रूपं केन साधितं केन सूत्रेण साधितम् इत्युक्ते अदसोसेर्दादुदोमः इति सूत्रेण साधितं तच्च सूत्रं कुत्र विद्यते परशास्त्रे विद्यते तर्हि परशास्त्रं तत् एवञ्च परशास्त्रेण अदसोसेर्दादुदोमः इति सूत्रेण मुत्वं कृतम् अमू इत्यत्र तस्य मुत्वम् इति व्यवहारः अमू इत्यत्र यत् मुत्वम् अनुभूयते तच्च मुत्वं परशास्त्रकार्येण निष्पन्नम् एवञ्च परशास्त्रीयं कार्यं विद्यते अवगतं वा एवञ्च अमू इत्यत्र तदनन्तरं किं सूत्रं प्रवर्तते प्रगृह्य संज्ञार्थम् अदसोमात् इति सूत्रेण प्रगृह्य संज्ञा क्रियते इदानीं शिष्यः पृच्छति कः संशयः भवता किमुक्तं पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रम् असिद्धमिति भवता उक्तम् इदानीं परं शास्त्रं किं परं शास्त्रम् अदसोसेर्दादुदोमः तेन शास्त्रेण सिद्धं कार्यं तावत् मुत्वं तच्च मुत्वम् आश्रित्य अदसोमात् कुत्र विद्यते प्रथमाध्यायस्य प्रथमपादस्य 12 सूत्रं विद्यते एवञ्च तत् पूर्वशास्त्रं तच्च कार्यं किं कार्यं प्रगृह्य संज्ञारूपं कार्यं तावत् पूर्वशास्त्रीयं कार्यं विद्यते एवञ्च परशास्त्रेण यत् मुत्वम् अस्ति तत् मुत्वम् आश्रित्य प्रगृह्य संज्ञा यदि क्रियते तर्हि मुत्वम् असिद्धं भवति किल भवता किमुक्तं पूर्वस्मिन् शास्त्रे प्रकृते पूर्वशास्त्रे प्रगृह्य संज्ञा कार्ये कर्तव्ये परं शास्त्रं परशास्त्रीयं कार्यं किं कार्यं तत् मुत्वम् असिद्धं भवति तर्हि प्रगृह्य संज्ञा कर्तुं यदा अस्माकम् इच्छा विद्यते प्रगृह्य संज्ञां कर्तुं यदा तावत् प्रयत्नं कुर्मः तदानीम् एतत् सूत्रं यदि आगच्छेत् अदसोमात् इति सूत्रं यदा तत् सन्निधिम् आगच्छेत् तर्हि तत् कार्यम् असिद्धं भवेत् तर्हि तत्र अमू इति रूपमेव न भवेत् तत्र अदौ इत्येव रूपं स्यात् अदौ इत्यत्र प्रगृह्य संज्ञा न कर्तुं शक्यते एवञ्च कथं वा पाणिनिः अदसोमात् इति संज्ञासूत्रं पूर्वशास्त्रे पठितवान् कार्यं तावत् यत् कार्यमिष्टं किं कार्यमिष्टं मुत्वं कार्यमिष्टं तच्च मुत्वं कार्यं तेन क्रियते अदसोसेर्दादुदोमः तत्सूत्रं कुत्र पठितवान् परशास्त्रे पठितवान् किमर्थं पठितवान् तर्हि कदापि एतत् कार्यं न भवति इत्युक्ते अमू इत्यस्य कदापि प्रगृह्य संज्ञा न भवति प्रकृतिभावः अपि न भवति तर्हि अमू आसाते इत्यादि रूपाणि नैव सिद्ध्यन्ति कथं वा कृतम् इति संशयः एवञ्च शास्त्रस्य निर्वाहः कर्तव्यः इत्युक्ते तत्र केनापि तत्र निर्वाहं कृत्वा केनापि निर्वहणेन इदं रूपं तावत् अस्माभिः साधनीयं
तदर्थमेव कश्चन प्रकारः अस्ति कार्यकालपक्षः इति तद्वदति सत्यम् अदसोमात् इति सूत्रं संज्ञासूत्रं किल आम् अस्माकं शास्त्रे कार्यकालपक्षः इति एकः पक्षः अङ्गीक्रियते आम् एवञ्च अदसोमात् इति सूत्रं किं करोति इत्युक्ते एतादृशस्थले कुत्र स्थले तत्र प्रगृह्यसंज्ञा कर्तव्या किल तदर्थम् एतत् सूत्रम् अदसोमात् इति सूत्रं किं करोति परशास्त्रं प्रति गच्छति कार्यार्थं संज्ञासूत्रं न केवलं पूर्वशास्त्रं परशास्त्रं प्रत्यपि गन्तुम् अर्हति तदर्थमेव एकः उपायः कार्यकालपक्षः कार्यकालपक्षः इति उपायम् अवलम्ब्य पूर्वशास्त्रमपि पूर्वभागे विद्यमानमपि सूत्रं परभागं प्रति इत्युक्ते परशास्त्रे प्रवर्तितुम् अर्हत्येव इति येनम् उपायम् आश्रित्य एतत् सूत्रं तत्र गच्छति तत्र गच्छेत् इत्युक्ते तत्र उपकार्यः कः तत्र कुत्र अपेक्षा विद्यते इत्युक्ते तद्वदति अन्यत् सूत्रं विद्यते अणः अप्रगृह्यस्य अनुनासिकः इति एकं सूत्रं तेन सूत्रेण अणः अण् सर्वत्र पूर्वेण नकारेण इति उच्यते एवञ्च अण् इत्युक्ते अकार इकार उकाराणाम् अनुनासिकः विधीयते कीदृश अकार इकार उकाराणाम् इत्युक्ते अप्रगृह्यस्य येषाम् अकार इकार उकाराणां प्रगृह्यम् इति संज्ञा नास्ति तेषाम् अण्वर्णानाम् अनुनासिकः भवति इति तत् सूत्रम् अणोप्रगृह्यस्यानुनासिकः पश्यन्तु एतत् सूत्रं कुत्र विद्यते अष्टमाध्यायस्य चतुर्थपादस्य 57तमं सूत्रं तर्हि अष्टमाध्यायस्य द्वितीयपादे अस्माभिः किं सूत्रं पठितम् अदसोसेर्दादुदोमः इति मुत्वविधायकं सूत्रं परशास्त्रे एव पूर्वत्र विद्यते तस्मिन्नेव परशास्त्रे चतुर्थपादे किम् अस्ति अणोप्रगृह्यस्यानुनासिकः तत्र अप्रगृह्यस्य इति पदं विद्यते इत्युक्ते प्रगृह्य भिन्नस्य यस्य अण्वर्णस्य प्रगृह्यमिति संज्ञा नास्ति तस्य इति तर्हि कार्यकालपक्षे यः शिष्यः विद्यते सः तावत् तत्र संज्ञासूत्रस्य यत्र पाठः तत्र तत्सूत्रं नावगच्छेत् सः विधिसूत्रस्य सन्निधौ एव सः अवगच्छेत् अणोप्रगृह्यस्य इत्यत्र अप्रगृह्यस्य इत्यत्र प्रगृह्य भिन्नं नाम प्रगृह्य भिन्नमिति निर्दिष्टं तर्हि प्रगृह्यं नाम किम् इति तस्य तत्र जिज्ञासा तत्र इत्युक्ते कुत्र अष्टमाध्यायस्य चतुर्थपादे 57तमं सूत्रं यत् विद्यते अणोप्रगृह्यस्य अनुनासिकः तस्य सूत्रस्य पठनवेलायां शिष्यः पृच्छति भोः प्रगृह्यं नाम किं नाम प्रगृह्यम् इति ज्ञाते एव प्रगृह्य भिन्नम् अहम् अवगन्तुं शक्नोमि अतः प्रगृह्यं नाम किम् इति भवान् पाठयतु इति तत्र पृच्छेत् तदानीं शिष्यः किं करोति प्रथमाध्यायस्य प्रथमपादस्य तत्र 12 सूत्रत्वेन यत् सूत्रं विद्यते अदसोमात् तत्सूत्रं तत्र आकृष्य तत्र इत्युक्ते अणोप्रगृह्यस्य अनुनासिकः इति विधिसूत्रस्य अनुनासिक विधिसूत्रस्य सन्निधिम् आकृष्य तत्र पाठयति किं पाठयति अदसः मात् अदस् इति प्रातिपदिकस्य अवयवीभूतः यः मकारः तस्मात् मकारात् परत्रयः ईकारः अथवा ऊकारः विद्यते तेषां तयोः प्रगृह्यमिति संज्ञा इति तत्र पठति एवञ्च तद्भिन्नस्य अणः एव अनुनासिकः इति शिष्यः तथा जानाति एवञ्च किं जातं कार्यकालपक्षे संज्ञासूत्रं स्वस्य प्रदेशम् इत्युक्ते स्वस्य प्रथमाध्याय तत्र पूर्वशास्त्रस्थत्वम् इति धर्मं विहाय परशास्त्रस्थं जातमिदानीं परशास्त्रे अपि अष्टमाध्यायस्य चतुर्थपादस्थं जातं तर्हि परशास्त्रे एव अणो तत्र अदसोसेर्दादुदोमः इति परशास्त्रे एव पूर्वशास्त्रं विद्यते एतत् परशास्त्रे एव ततोपि परं विद्यते कस्य सूत्रस्य सन्निधौ अस्ति इत्युक्ते अणोप्रगृह्यस्य अनुनासिकः इति एवञ्च इदानीं परशास्त्रे एव पूर्वशास्त्रं विद्यते अदसोसेर्दादुदोमः परशास्त्रे एव परशास्त्रं विद्यते अदसोमात् इति सूत्रं संज्ञासूत्रं कस्य सन्निधौ
अणोप्रगृह्यस्य अनुनासिकः इति सूत्रस्य सन्निधौ एवञ्च अत्यन्तं परं जातम् इदानीं त्वया किं पृष्टम् अमू आसाते इत्यत्र अमू इति मुत्वं केन सूत्रेण सिद्ध्यति परशास्त्रस्थेन अदसोसेर्धातुदोमः इति सूत्रेण सिद्ध्यति तादृशं मुत्वम् आश्रित्य अदसोमात् इति पूर्वशास्त्रस्थेन पूर्वशास्त्रमिति न पूर्वभागस्थत्वेन अथवा सपादसप्ताध्यायीस्थत्वेन सूत्रेण कथं वा प्रगृह्य संज्ञा कर्तुं शक्यते इति किल पृष्टम् इदानीं किं जातं कार्यकालपक्षे एतत् पूर्वशास्त्रीयं न अपि तु परशास्त्रीयम् इत्युक्ते परशास्त्रे एव मुत्वविधायकसूत्रापेक्षया अत्यन्तं परं जातं त्रिपाद्यामपि पूर्वं प्रति परम् असिद्धम् इति उक्तं त्रिपाद्यामपि पूर्वं प्रति परम् असिद्धं कः अभिप्रायः त्रिपाद्यामपि अत्यन्त परकार्यकरण अनन्तरं त्रिपाद्यामेव पूर्वकार्यं तावत् न कर्तव्यम् इति तात्पर्यम् इदानीं तादृशक्लेशः नास्ति त्रिपाद्याम् एव मुत्वं तावत् पूर्वं विद्यते तस्मिन्नेव तस्यामेव त्रिपाद्यां प्रगृह्यसंज्ञा तावत् प्रगृह्यसंज्ञा विधायकं तावत् परं जातम् एवञ्च अमू आसाते इत्यत्र परशास्त्रे एव पूर्वत्र विद्यमानेन परभागे एव त्रिपाद्यामेव पूर्वत्र विद्यमानेन अदसोसेर्धातुदोमः इति सूत्रेण प्रथमं मुत्वं भवति तदनन्तरं तत्र एव अत्यन्तं परत्र विद्यमानेन अदसोमात् इति सूत्रेण अणोप्रगृह्यस्य अनुनासिकः इति सूत्रेण साकम् एकवाक्यतां गतेन अदसोमात् इति सूत्रेण अत्र प्रगृह्यसंज्ञा भवति तदनन्तरं तावत् पृथक्प्रगृह्याः अचिनित्यम् इत्यनेन प्रकृतिभावः सः अन्यः विषयः एवं रीत्या भवति इति निर्वाहः कृतः एतेन किं ज्ञायते इत्युक्ते कार्यकालपक्षः यथोद्देशपक्षः इति एतादृशपक्षव्यवहाराः केवलं सम्प्रदायार्थम् इति न अपि तु शास्त्रनिर्वाहार्थम् एते अपेक्ष्यन्ते केवलं छात्रापेक्षया एव एतौ पक्षौ इति न अभिप्रायः इति एवं ज्ञेयं तद्वदति संज्ञाशास्त्रस्य तु कार्यकालपक्षे एवम् अन्वयः कर्तव्यः संज्ञाशास्त्रस्य कार्यकालपक्षे तु न पृथग्वाक्यार्थबोधः किन्तु प्रदेशवाक्यार्थेन सहैव अतएव अणोप्रगृह्यस्य अनुनासिकः इत्येतदेकवाक्यतापन्नम् अदसोमात् इत्येतत् प्रति मुत्वादि न असिद्धम् किं कारणम् असिद्धत्वस्य कार्यार्थतया पश्यन्तु पूर्वत्र असिद्धम् इति वदति पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रं नाम सूत्रं नाम वाक्यं केवलम् एकं वाक्यम् असिद्धम् इति कथनेन किमपि फलं नास्ति एवञ्च पूर्वस्मिन् कार्ये कर्तव्ये परं कार्यम् असिद्धम् एवञ्च असिद्धं कस्य अभिप्रायेण असिद्धत्वम् असिद्धिः उच्यते इत्युक्ते कार्य अभिप्रायेण कार्यमेव पूर्वशास्त्रेण यत् कार्यं कृतं परशास्त्रेण यत् कार्यं कृतं तयोः कार्ययोः मध्ये परशास्त्रकार्यकरण अनन्तरं परशास्त्रीयं कार्यम् आश्रित्य पूर्वशास्त्रीयं कार्यं न कर्तव्यम् इति अभिप्रायः तद्वदति असिद्धत्वस्य कार्यार्थतया असिद्धत्वं किमर्थं विद्यते कार्यार्थं विद्यते कार्यार्थतया कार्यज्ञानोत्तरमेव तत् प्रवृत्तिः एवञ्च अस्य सिद्धिः भवति वा अस्य असिद्धिः भवति वा इति कदा भवति कार्यज्ञान अनन्तरमेव कार्यज्ञानं नाम किम् इत्युक्ते विधिसूत्रेण यत् कार्यं विद्यते तदेव कार्यज्ञानं तस्य कार्यस्य ज्ञानमेव कार्यज्ञानम् इति उच्यते एवञ्च केवलं संज्ञासूत्रं पूर्वशास्त्रे विद्यते इति कारणादेव तदपेक्षया परं शास्त्रम् असिद्धम् इत्युक्ते प्रथमम् अस्माभिः विचारः कृतः किल अदसोमात् इति पूर्वशास्त्रापेक्षया मुत्वं तावत् असिद्धम् इति कथनं तावत् उचितं न यतः असिद्धं सिद्धम् इति व्यवहारः कार्यविषये एव अदसोमात् इति कार्यसूत्रं नास्ति तत्तावत् कार्यं नाम विधिः अदसोमात् इति कार्यसूत्रं नास्ति अपि तु संज्ञासूत्रम् अतः तत् सिद्धिः भवति वा असिद्धिः भवति वा इति परीक्षा कुत्र कर्तव्या इत्युक्ते उभयोः कार्ययोः मध्ये उभयोः विधिसूत्रयोः मध्ये एवञ्च अदसोसेर्धातुदोमः तदनन्तरं तत्र अणोप्रगृह्यस्य अनुनासिकः इति सूत्रस्य
एकवाक्यतापन्नं किं सूत्रं विद्यते अदसोमादिति सूत्रं तत्र कार्यप्रदेशे एव सिद्धत्वम् असिद्धत्वम् इति उभयोः विचारः कर्तव्यः कार्यज्ञानोत्तरमेव तत्प्रवृत्तिः उभयोः कार्ययोः ज्ञान अनन्तरमेव तत्र उभयोः कार्ययोः नाम विधेययोः उभयोः कार्ययोः तत्र प्रसक्त्यनन्तरमेव इत्युक्ते पूर्वशास्त्रीयं किञ्चित् कार्यम् एकस्मिन्नेव लक्ष्ये प्रवर्तेत परशास्त्रीयं किञ्चित् कार्यम् एकस्मिन्नेव लक्ष्ये तस्मिन्नेव लक्ष्ये प्रसज्येत उभयोः प्रसक्तयोः तत्र उभयोः मध्ये किं वा सूत्रं कतरतु सूत्रम् असिद्धम् इति तस्यामेव अवस्थायां कर्तव्यं तदर्थमेव पूर्वत्र सिद्धम् इति सूत्रम् आरब्धम् इति तद्वदति कार्यज्ञानं च कार्यज्ञानं कदा भवति प्रदेशदेशे एव तत्र कुत्र प्रदेशदेशः नाम अमू आसाते इति प्रक्रिया विद्यते तस्मिन् प्रदेशे यदा सूत्रद्वयं विधिसूत्रद्वयम् आगच्छतः तदानीमेव तत्तत् सूत्रस्य एतत् सूत्रं पूर्वशास्त्रीयं विद्यते वा एतद् विधिसूत्रं परशास्त्रीयं विद्यते वा एवञ्च परशास्त्रस्य अधः विद्यमानं तद् उपकारकत्वेन विद्यमानं संज्ञासूत्रं सिद्धं वा असिद्धं वा इति तस्मिन्नेव सन्दर्भे अस्माभिः विचारः कर्तव्यः कार्यज्ञानं च प्रदेशदेशे एव इति तद्देशस्थस्य असिद्धत्वं तद्देशस्थस्य एव असिद्धत्वम् एवञ्च इदानीं पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रम् असिद्धम् इति न भवति किं कारणं पूर्वशब्देन कस्य अपेक्षया पूर्वः अदसोसेर्दादुदमः इति सूत्रापेक्षया पूर्वशास्त्रम् अदसोमात् इति सूत्रम् इदानीं न भवति किं जातम् इदानीं तावत् तत् स्वस्थानं त्यक्त्वा कार्यकालपक्षे तत्र परशास्त्रीयं जातं परशास्त्रं जातम् अतः पूर्वग्रहणेन अग्रहणात् पूर्वत्रासिद्धम् इत्यत्र विद्यमान पूर्वशब्देन अदसोमात् इति सूत्रस्य ग्रहणं नास्ति एवं तद्बाधोत्तरमेव विरोधप्रति एतावत्पर्यन्तम् एकः विषयः तदनन्तरं विप्रतिषेधे परं कार्यमिति सूत्रस्य कथं वा सञ्चारः इति समान्तरकक्ष्यायां पश्यामः श्रीगुरुभ्यो नमः।